इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्य वार्ताः। विश्व स्वास्थ्य संघटनेन देशे कोविड 19 महामार्याः वृद्धिम् आलक्ष्य चीनदेशे कोविड 19 संवर्धित प्रकरणानां स्थितौ चिन्ता अभिव्यक्ता। प्रधानमन्त्री नेपालदेशस्य कांग्रेस दलाध्यक्षश्च शेर बहादुर देउबावर्यः संसदीय दल नेतृरूपेण चितः। वाणिज्य उद्योग मन्त्रिणा पीयूष गोयलेन ह्यः नवदिल्ल्यां प्रमुख सेवा केन्द्रस्य भारतीय प्रैष्य विभागस्य च माध्यमेन सर्वकारीय ई मार्केट प्लेस इत्येताः सम्बद्धाः सेवाः प्रारम्भीकृताः। अपि च क्रीडावार्तासु। भारत बांग्लादेशयोर्मध्ये अनुवर्तमानायाः द्विस्पर्धात्मिकायाः निकषस्पर्धा मालिकायाः द्वितीयं दन्दम् अद्य ढाकास्थे शेरे बांग्ला राष्ट्रिय क्रीडांगणे क्रीडिष्यते। इदानीं वार्ताः विस्तरेण। विश्व स्वास्थ्य संघटनेन देशे कोविड 19 महामार्याः वृद्धिम् आलक्ष्य चीनदेशे कोविड 19 संवर्धित प्रकरणानां स्थितौ चिन्ता अभिव्यक्ता। ह्यः एकस्मिन् साप्ताहिकी वार्ताहर सम्मेलने विश्व स्वास्थ्य संघटनस्य महानिदेशकेन टेड्रोस अदनोम घेब्रियेसुस इत्यनेन निगदितं यत् महामार्याः कृते उपलब्धेषु सौविध्येषु आवश्यकतासु च विस्तृतायाः सूचनायाः आवश्यकता वर्तते। वाणिज्य उद्योग मन्त्रिणा पीयूष गोयलेन ह्यः नवदिल्ल्यां प्रमुख सेवा केन्द्रस्य भारतीय प्रैष विभागस्य च माध्यमेन सर्वकारीय ई मार्केट प्लेस इत्येताः सम्बद्धाः सेवाः प्रारम्भीकृताः। अस्मिन् अवसरे श्री गोयलः प्रोक्तवान् यत् अनया सेवया देशे बृहत्तमेषु स्तरेषु क्रय प्रक्रियासु परिवर्तनम् आगतम्, येन सार्वजनिक क्रय प्रक्रियासु आवश्यकी पारदर्शिता आगमिष्यति। प्रधानमन्त्री नेपालदेशस्य कांग्रेस दलाध्यक्षश्च शेर बहादुर देउबावर्यः संसदीय दल नेतृरूपेण चितः। नेपाले सिंहदरबारस्थे पीपी कार्यालये सम्पन्ने राष्ट्रिय कांग्रेस संसदीय दलस्य नेतृनिर्वाचने शेर बहादुर देउबा गगनथापा इत्यमुम् 41 मतान्तरैः पराजितवान्। देउबा इत्यस्य पक्षे 64 मताः तथैव थापा इत्येतस्य पक्षे च केवलं 25 मताः समधिगताः। एतेन विजयेन सह देउबा नवशासने प्रधानमन्त्री पदस्य दलपक्षतः प्रत्याशी भविष्यति। अवधेयं वर्तते यत् राष्ट्रिय कांग्रेस दलं स्वीय संसदीय दलस्य नेतुः निर्वाचनाय निर्वाचन सम्बद्धेषु 7 राजनीतिक दलेषु एकमात्रमेव स्थितम्। केन्द्रीय मन्त्री डॉ भारतीय प्रवीण पवार प्रावोचत् यत् अनुसूचित जनजाति घटकेभ्य आवंटन राशि 14.2 वित्तवर्षस्य 37.4 कोटि रूप्यकाणां राशित संवर्ध्य 22.2 वर्षे उत वा अस्मिन् वित्तवर्षे 85.5 कोटि रूप्यकाणि जातानि। जनजातीय सशक्तिकरणाय प्रशासनेन उत्थापितानां पदक्षेपाणां विषये वार्ताहरान् सम्बोधयता डॉ पवार इत्यनया प्रोक्तं यत् अनुसूचित जाति सम्बद्धेभ्यः छात्रेभ्यः विभिन्नाः छात्रवृत्ति योजनाः अपि प्रशासनेन प्रचालिताः सन्ति, याभिः आईआईटी आईआईएम इत्यादिषु संस्थासु प्रवेशार्थं साहाय्यं मिलिष्यति। भारत बांग्लादेशयोर मध्ये अनुवर्तमानायाः द्विस्पर्धात्मिकायाः निकषस्पर्धा मालिकायाः द्वितीयं दन्दम् अद्य ढाकास्थे शेरे बांग्ला राष्ट्रिय क्रीडांगणे क्रीडिष्यते। स्पर्धा एषा भारतीय समयानुसारं प्रातः 9 समारप्स्यते। अवधेयं वर्तते यत् द्विस्पर्धात्मिकायां श्रृंखलायाम् अस्यां प्रथमं द्वन्द्वं विजित्य भारतीय दलं 1-0 इत्यन्तरालेन अग्रेसरत्वं भजते। बांग्लादेश यात्रानन्तरं भारतीय दलं श्रीलंका दलं विरुध्य 30 विंशति प्रतिविंशति स्पर्धा मालिकां क्रीडिष्यति।